अथ षट्षष्टितमः सर्गः। एवमुक्तो हनुमता रामो दशरथात्मजः तम् मणिम् हृदये कृत्वा रुरोद सह लक्ष्मणः। तम् तु दृष्ट्वा मणिश्रेष्ठम् राघवः शोककर्षितः नेत्राभ्यामश्रुपूर्णाभ्याम् सुग्रीवमिदमब्रवीत् यथैव धेनुः स्रवति स्नेहाद्वत्सस्य वत्सला तथा ममापि हृदयम् मणिश्रेष्ठस्य दर्शनात्। मणिरत्नमिदम् दत्तम् वैदेह्याश्वशुरेण मे वधूकाले यथा बद्धमधिकम् मूर्ध्नि शोभते। अयम् हि जलसम्भूतो मणिः प्रवरपूजितः यज्ञे परमतुष्टेन दत्तः शक्रेण धीमता। इमम् दृष्ट्वा मणिश्रेष्ठम् तथा तातस्य दर्शनम् अद्यास्म्यवगतः सौम्य वैदेहस्य तथा विभोः। अयम् हि शोभते तस्याः प्रियाया मूर्ध्नि मे मणिः अद्यास्य दर्शनेनाहम् प्राप्ताम् तामिव चिन्तये। किमाह सीता वैदेही ब्रूहि सौम्य पुनः पुनः परासुमिवतो येन सिञ्चन्ती वाक्यवारिणा। इतस्तु किम् दुःखतरम् यदि मम वारि सम्भवम् मणिम् पश्यामि सौमित्रे वैदेहीमागताम् विना। चिरम् जीवति वैदेही यदि मासम् धरिष्यति क्षणम् वीरण जीवेयम् विना तामसि ते क्षणाम्। नय मामपि तम् देशम् यत्र दृष्टा मम प्रिया न तिष्ठेयम् क्षणमपि प्रवृत्तिमुपलभ्य च। कथम् सा मम शुश्रोणी भीरुभीरुः सती तदा भयावहानाम् घोराणाम् मध्ये तिष्ठति रक्षसाम्। शारदस्तिमिरोन्मुक्तो नूनम् चन्द्र इवाम्बुदैः आवृतो वदनम् तस्या न विराजति साम्प्रतम्। किमाह सीता हनुमंस्तत्त्वतः कथयस्व मे एतेन खलु जीविष्ये भेषजेनातुरो यथा। मधुरा मधुरालापा किमाह मम भामिनी मद्विहीना वरारोहा हनुमन् कथयस्व मे। दुःखाद्दुःखतरम् प्राप्य कथम् जीवति जानकी। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षट्षष्टितमः सर्गः।